केशपाशधृतपिञ्चिकाविततिसञ्चलन्मकरकुण्डलं हारजालवनमालिका ललितमङ्गरागघनसौरभं पीतचेलधृतकाञ्चिकाञ्चितमुदञ्चदंशुमणिनूपुरं रासकेलिपरिभूषितं तव हि रूपमीश कलयामहे। तावदेव कृतमण्डने कलितकञ्जुलीककुचमण्डले गण्डलोलमणिकुण्डले युवतिमण्डले तपरिमण्डले अन्तरा सकलसुन्दरीयुगळमिन्दिरारमणसञ्चरन् मञ्जुळां तदनुरासकेलिमयि कञ्चनाभसमुपादधा। वासुदेव तव भासमानमिह रासकेलिरससौरभं दूरतोऽपि खलु नारदागतितमाकलय्य कुतुकाकुला। वेषभूषणविलासपेशलविलासिनी शतसमावृता नाकतो युगपदागता वियति वेगतोऽथ सुरमण्डली। वेणुनादकृततानदानकलगानरागगतियोजनालोभनीय मृदुपादपातकृततालमेलनमनोहरं पाणिसङ्क्वणितकङ्कणं च मुहुरं सलम्बितकराम्बुजं श्रोणिबिम्बचलदम्बरं भजत रासकेलिरसडम्बरं। स्पर्धया विरचितानुगानकृततारतारमधुरस्वरे नर्तने ललिताङ्गहारलुलिताङ्गहारमणिभूषणे सम्मदेन कृतपुष्पवर्षमलमुन्मिषद्दिविशदां कुलं चिन्मये त्वयि निलीयमानमिव सम्मुमोह सवधूकुलं। स्विन्नसन्नतनुवल्लरी तदनु कापि नाम पशुपाङ्गनां कान्तमं समवलम्बते स्म तव तान्तिभारमुकुलेक्षणां। काचिदाचलितकुन्तलानवपटीरसारघनसौरभं वञ्चनेन तव सञ्चुचुम्बभुजमञ्चितोरुपुळकाङ्कुरा। कापि गण्डभुवि सन्निधाय निजगण्डमाकुलितकुण्डलं पुण्यपूरनिधिरन्ववाप तव पूगचर्वितरसामृतम्। इन्दिराविहृतिमन्दिरं भुवनसुन्दरं हि नटनान्तरे त्वामवाप्य ददुरङ्गना किमु न सम्मदोन्मददशान्तरम्। गानमीश विरतं क्रमेण किल वाद्यमेलनमुपारतं ब्रह्मसम्मदरसाकुला सदसि केवलं ननुतुरङ्गना। नाविदन्नपि च नीविकां किमपि कुन्तलीमपि च कञ्चुलीं ज्योतिषामपि कदम्बकं दिवि विलम्बितं किमपरं ब्रुवे। मोदसीं निभुवनं विलाप्य विहृतिं समाप्य च ततो विभो केलिसंहृदितनिर्मलाङ्गनवघर्मलेश सुभगात्मनां। मन्मथासहनचेतसां पशुपयोषितां सुकृतचोदिता तावदा कलितमूर्तिरादधितमारवीरपरमोत्सवान्। केलिभेदपरिलोलिताभिरतिलालिताभिरबलालिभिः स्वैरमीशननुसूरजापयसि चारुनाम विहृतिं यथा। काननेऽपि च विसारि शीतलकिशोरमारुतमनोहरे सूनसौरभमये विलेसितविलासिनी शतविमोहनं। कामिनीरिति हि यामिनीषु खलु कामिनीयकनिधे भवान् पूर्णसम्मदरसार्णवं कमपि योगिगम्यमनुभावयन्। ब्रह्मशङ्करमुखानपीह पशुपाङ्गनासु बहुमानयन् भक्तलोकगमनीयरूपकमनीयकृष्णपरिपाहि मां। भक्तलोकगमनीयरूपकमनीयकृष्णपरिपाहि माम्।